ग्रहणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतं पीडां हरतु मे रविः। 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 रोहिणी शस्सुधा मूर्तिस्सुधागात्रस्सुराशिनः विषमस्थानसम्भूतं पीडां हरतु मे विदुः। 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 भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। भूमिपुत्रो महातेज जगतां वयकृत्साद वृष्टिकृत् सृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः
सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणाञ्च पीडां हरतु मे भृगुः।
दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्ताराग्रहाणाञ्च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दाचारः प्रसन्नात्मा पीडां हरतु मे शनिः
अनेकरूपवर्णैश्च शतशोधसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। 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 महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि। महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशच्च पीडां हरतु मे शिखि।